श्रीगुरुभ्यो नमः। नारायणीयं दशकं 3 श्लोका 6। भवद्भक्तिः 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 तावत् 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 भवद्भक्तिस्तावत् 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 प्रमुखमधुरा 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 त्वद्गुणरसात् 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 भवद्भक्तिस्तावत् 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 प्रमुखमधुरा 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 त्वद्गुणरसात् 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 भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किम् अपि आरूढा चेत् किम् अपि आरूढा चेत् किम् अपि आरूढा चेत् किमपि आरूढा चेत् किमप्यारूढा चेत् किमप्यारूढा चेत् किमप्यारूढा चेत् अखिल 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 परितापप्रशमनी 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 अखिल परितापप्रशमनी अखिल परितापप्रशमनी अखिल परितापप्रशमनी किमप्यारूढा चेत् किमप्यारूढा चेत् किमप्यारूढा चेत् अखिल परितापप्रशमनी अखिल परितापप्रशमनी अखिल परितापप्रशमनी किमप्यारूढा चेत् अखिल परितापप्रशमनी किमप्यारूढा चेत् अखिल परितापप्रशमनी किमप्यारूढा चेत् अखिल परितापप्रशमनी भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेत् अखिल परितापप्रशमनी किमप्यारूढा चेत् अखिल परितापप्रशमनी किमप्यारूढा चेत् अखिल परितापप्रशमनी भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेत् अखिल परितापप्रशमनी भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेत् अखिल परितापप्रशमनी भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेत् अखिल परितापप्रशमनी पुनः च अन्ते पुनः च अन्ते पुनः च अन्ते पुनश्चान्ते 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 स्व अन्ते स्व अन्ते स्व अन्ते स्वान्ते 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 पुनश्चान्ते स्वान्ते पुनश्चान्ते स्वान्ते पुनश्चान्ते स्वान्ते विमलपरिबोध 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 उदयमिलत् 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 विमलपरिबोधोदयमिलत् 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 पुनश्चान्ते स्वान्ते पुनश्चान्ते स्वान्ते पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलत् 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 पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलत् पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलत् पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलत् महा आनन्द अद्वैतम्
महा आनंद अद्वैतम महा आनंद अद्वैतम महानंदाद्वैतम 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 दिशति किमतः दिशति किमतः दिशति किमतः प्रार्थ्यम् अपरं प्रार्थ्यम् अपरं प्रार्थ्यम् अपरं महानंदाद्वैतं दिशति महानंदाद्वैतं दिशति महानंदाद्वैतं दिशति किमतः प्रार्थ्यमपरं किमतः प्रार्थ्यमपरं किमतः प्रार्थ्यमपरं महानंदाद्वैतं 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 दिशति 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 किमतः प्रार्थ्यमपरं किमतः प्रार्थ्यमपरं किमतः प्रार्थ्यमपरं महानंदाद्वैतं दिशति किमतः प्रार्थ्यमपरं महानंदाद्वैतं दिशति किमतः प्रार्थ्यमपरं महानंदाद्वैतं दिशति किमतः प्रार्थ्यमपरं पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलत् पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलत् पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलत् महानंदाद्वैतं दिशति किमतः प्रार्थ्यमपरं महानंदाद्वैतं दिशति किमतः प्रार्थ्यमपरं महानंदाद्वैतं दिशति किमतः प्रार्थ्यमपरं पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलत् महानंदाद्वैतं दिशति किमतः प्रार्थ्यमपरं पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलत् महानंदाद्वैतं दिशति किमतः प्रार्थ्यमपरं पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलत् महानंदाद्वैतं दिशति किमतः प्रार्थ्यमपरं भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेत् अखिलपरितापप्रशमनी किमप्यारूढा चेत् अखिलपरितापप्रशमनी किमप्यारूढा चेत् अखिलपरितापप्रशमनी भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेत् अखिलपरितापप्रशमनी भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेत् अखिलपरितापप्रशमनी भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेत् अखिलपरितापप्रशमनी पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलत् पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलत् पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलत् महानंदाद्वैतं दिशति किमतः प्रार्थ्यमपरं महानंदाद्वैतं दिशति किमतः प्रार्थ्यमपरं महानंदाद्वैतं दिशति किमतः प्रार्थ्यमपरं पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलत् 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 महानंदाद्वैतं दिशति किमतः प्रार्थ्यमपरं भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेत् अखिलपरितापप्रशमनी पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलत् महानंदाद्वैतं
दिशति किमतः प्रार्थ्यमपरं भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेत् अखिलपरितापप्रशमनी पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलत् महानन्दाद्वैतं दिशति किमतः प्रार्थ्यमपरं भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेत् अखिलपरितापप्रशमनी पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलत् महानन्दाद्वैतं दिशति किमतः प्रार्थ्यमपरम् भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेत् अखिलपरितापप्रशमनी पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलन् महानन्दाद्वैतं दिशति किमतः प्रार्थ्यमपरम् भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेत् अखिलपरितापप्रशमनी पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलन् महानन्दाद्वैतं दिशति किमतः प्रार्थ्यमपरम् भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेत् अखिलपरितापप्रशमनी पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलन् महानन्दाद्वैतं दिशति किमतः प्रार्थ्यमपरम्।